अतुलश्चरवो भीमः समयज्ञो हविर्हवे सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः संस्थानस्थानदो ध्रुवः परद्भ्यः परमस्पष्टस्पृष्टः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षतः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानः प्रमाणम् बीजमव्ययम् अनकोलश्च तावर्तः पद्मे